अस्य आदित्यहृदयस्तोत्रस्रागस्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्म देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जयसिद्धौ च विनियोगः ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतै च समागम्य द्रष्टुमव्यागतो ऋणम् उपागम्या 브వీద్రామం అగస్త్యో భగవాన్ ఋషిః రామ రామ మహాబాహో శృణు గుహ్్యం సనాతనమ్ ఏన సర్వానరీన్ వత్స సమరే విజయశ్శసి ఆదిచ్ఛ హృదయం పుణ్యం సర్వశత్రు వినాశనమ్ జయవహమ్ జపే నిత్యం अक्षयम् परमम् शिवम् सर्व सर्वपापप्रणाशनं, माङ्गळ्यम् आयुर्वर्धनमुत्तमम् पाप प्रणाशनम् चिन्ता रश्मिमन्तम् समुद्यन्तम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येषः तेजस्वीरस्वि भावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रोदनदः कालोऽयमः सोमोह्यपाम्पतिः पितरो ध्याः अश्विनौ मरुतो मनुः वायुः वह्निः प्रजा प्राणः ऋतु प्रभाकरः आदित्यः सविता सूर्यकगः गगः ऊषागवस्ति मान् सुवर्ण दिवाकरः हरिदश्व सहस्रार्चिः सप्त सप्तिर्मरीचिमान् न् तिमिरोन्मदनः शम्भुस्तष्टा मार्ताण्ड अंशुमान् हिरण्य शिशिरस्तपनो शिथिरस्तपनो भास्करो रविः अग्नि गर्भोदिते पुत्रः शङ्कः व्योमनादस्तमो वेदी यजुः सामपारगः मित्रो विन्द्य वीदि आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः भवोद्भवः अधिपो विश्व तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते, ते नमः पूर्वाय गिरये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदिचाय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्म प्रचण्डाय नमोऽस्तु ते ब्रह्मे सानाच्युतेशाय सूर्यादि च वर्षसे बास्वते सर्वभक्षाय रौद्राय नमः तमग्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतज्ञाय देवाय ज्योतिषाम्पतयेन्नमः तप्त चामीकराबाय वह्नये विश्वकर्मणे समस्तमोऽभिनिज्ञाय रुचये लोकसाक्षिणे नासायत्येष वैभूतम् तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुतेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रम् च पलम् चैवाग्निहोतॄणाम् वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि ृचानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृत्स्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवः पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम् ये तत् त्रिगुणितम् जत्वा युद्धेषु विजयष्यसि अस्मिन् क्षणे महाभ हो रावणम् त्वम् वदिष्यसि एवमुक्त्वा तदागस्यो जगाम च यदागतम् एतत् श्रुत्वा महातेजा नष्टशोको शोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्य सुचुर्भूत्वा धनुरादा य वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन यत्नेन महता द्रुतोऽभवत् अदर रामम् मुदितमनाः परमम् प्रहृष्यमाणः निशि निशिचरपति सञ्चयम् विदित्वा सुरगणमज्जगतो वच नमो आदिचाय नमः लोकाः समस्तासुखिनो भवन्तु ॐ शान्तिः शान्तिः शान्तिः